इदानीं पूर्णकालिकरूपेण अत्र संस्कृतभारत्यां सेवां ददति। अत्र प्रमुखरूपेण कार्यं निर्वहन्ति। पश्यतु, यदि कुत्रापि गमनं भवति, अस्माकं गृहस्य एकम् उदाहरणं चिन्तयतु। गृहे यदि कःपि कर्ता भवति, मुखिया भवति, तर्हि सः यदि भवति, सः सम्यक्तया कार्यं सम्पादयति, तदेव सर्वाणि कार्याणि सम्पादितानि भवन्ति सम्यक्तया, भवन्ति न वा? तद्वदेव तथैव इमे महोदयाः अस्माकं अभिभावकत्वेन अत्र विराजमानाः सन्ति। अस्माकं समेषां मार्गदर्शनं कुर्वन्ति। समये समये कुत्र किम् अपेक्षितं, किं न अपेक्षितं, तद्विषये अपि मार्गदर्शनं कुर्वन्ति। महोदयं निवेदयामि यत् स्वीयवचोभिः समेषां परिचयम्, अस्माकं मार्गदर्शनं कुर्वन्तु इति। सांगपदक्रमोपनिषदैर्यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणाः देवाय नमः। परम्बा माँ भारती, वाग्देवी माँ सरस्वती, अस्माकं चतुर्दशदिनात्मकं आवासीय प्रशिक्षण वर्गस्य उद्घाटन अवसरे उपस्थिताः सर्वे संस्कृत अनुरागिणः, मित्राणि, बान्धवाः, शिक्षकाः, आत्मीयाः, प्रबन्धकाः, भगिन्यश्च। भवन्तः सर्वे इदानीं बाबा विश्वनाथस्य नगर्यां यत्र मातु गंगायाः पवित्रा निर्मला धारा प्रवहति, तस्यां भूम्यां भवन्तः समागताः। तस्यां भूम्यामस्ति अस्माकं एषा संवादशाला। तो संवादशालायां भवतां सर्वेषाम् अहं हार्दिकं स्वागतम् अभिनन्दनं करोमि। मूलरूपेण भवन्तः संस्कृत सम्भाषणरूपेण अत्र समागताः। तो मुख्यमस्ति अहं किमर्थम् आगतः, मम आगमनस्य उद्देश्यं किम्? तो तत् सर्वदा स्पष्टता भवेत्। अहं किमर्थम् आगतः, किं निमित्तम् आगतः, मम आगमनस्य उद्देश्यं किम् इति भावः निरन्तरं हृदये आवश्यकः। यदा एतादृशः भावः हृदये निरन्तरं भविष्यति, अहं किमर्थम् आगतः, उत्तरम् अहं संस्कृतेन सम्भाषणार्थम् आगतः। किमर्थम् आगतः? संस्कृतेन कि अन्य भाषा सम्भाषणार्थम्? किमर्थम् आगतः? संस्कृतेन सम्भाषणार्थं वा अन्य भाषया? तो मम मूल उद्देश्यं किम्? मम उद्देश्यस्य सर्वदा मम संज्ञानं भवेत्, ज्ञानं भवेत्। यदा ज्ञानं भविष्यति तदा भवन्तः बहु शीघ्रं सम्भाषणं करिष्यति। यस्मिन् क्षणे स्वस्य लक्ष्यं विस्मरिष्यन्ति, ओहो मम लक्ष्यम् इदमासीत्, पश्यतु कीदृशं व्यवहारं कुर्वन् अस्मि, आचरणं कुर्वन् अस्मि, तर्हि भवतः लक्ष्यस्य सिद्धिः न भवति। अतः मम लक्ष्यं शीघ्रातिशीघ्रं पूर्णं भवेत्। तदर्थं मया संस्कृतेन सम्भाषणं करणीयं। कथं सम्भाषणं करणीयं?
संस्कृतेन एव सम्भाषणं करणीयं। यदा संस्कृतेन सम्भाषणं करिष्यामः तदा अस्माकं लक्ष्यं बहु शीघ्रं पूर्णं भवति। तो संस्कृतस्य धारा तो गंगा एव अस्ति। तो गंगा यावत् प्रवहति, गंगा यावत् प्रवहति तावत् तस्याः निर्मलतायाः प्रभावः अधिकम् अधिकं दृश्यते। यावत् प्रवहति तावत् शुद्धता भवति, यावत् प्रवहति तावत् तस्य वेगः वर्धितः